श्री सदानन्द सद्गुरु साईना so <laughs>

स्वमेव स्वमेव विद्या स्वमेव विज्ञा स्वमेव स्वमेव सर्वम मम देव देव कायेन वाचा मनेंद्रयर्वा बुद्धिआत्मना वा प्रकृतिस्वाभावात् करोमि अध्य सकलं परस्मै नारायणायति समर्पयामि अच्युतं केशवं रामनारायणं श्री रामोदரம் वासुदेवं हरिं श्रीधरं माधवं कृपिकावलं जनकीनायकं रामचंद्रं वदे हरे राम हरे राम हरे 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 कृष्ण कसेरे स्तवावे अनन्ता तुलाते कसेरे नमावि अनन्ता मुखा Please सदा सस्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थानसंभारहेतुं स्वभक्ते चयामानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं भवद्वां तविद्वांसमार्ताण्डमिड्यं मनो व्यापकं निर्मलं निर्गुणत्वां रमामेश्वरं सद्गुरुं सारिनाथं भवां भोदिमग्नादिता बुद्ध्या सफर्यादि सेवां कुर्वतां मुक्तिमुक्ति प्रदन्तं नमामीश्वरम् सद्गुरुं सायिनाथम् अनेका राममेवाभिरामम् सदा सज्जनय संस्कृतम् सन्न मद्भे कृपानिधेखिल नृणां सर्वार्थसिद्धिप्रद युष्मत्पादरजप्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेश पादकमलान् न्यान्यच्छरण्यं मम साइरूपधर रागोत्तमं भक्तकामविबुद्रुमं प्रभुम् माययोपहत चित्तशुद्धये चिन्तयाम्यमर्निशं मुदा शरत् सुधांशु प्रतिमं प्रकाशं कृपात पत्रं तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु उपासनादैवत सायिनाथ तवैर्मयोपासनि नास्तु तस्त्वम् रमेन्मनोन्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजल्मार्जितपापसंशयो भवेद्भवत्पादसरोज दर्शनात् क्षमस्व सर्वान्धपरान्धपुञ्जकान् प्रसीद साये दयानिधे श्री साईनाथचरणामृतपोतचित्तास्सत्पादसेवनरतः सततं च भक्त्या संसारजन्यधुनितोर्धवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ते स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवे रुसो मम प्रियाम्बिका बन्धु बन्धुहि श्वशुरसा सुबाई रुसो न गुरु गुरुसायि मा मरी रुसो पुसो न सुन त्या मजन भ्रातृजाया पुसो पुसो न प्रियसो यरे प्रियसगे न द्याते पुसो सो सुरदना सखा स्वजननाप्तबन्धु पुसो परे गुरु गुरुशा कहे ऋषो उषो न बला मूले तरुणरुधहि ना पुसो पुसो न गुरुधा कुटे भज थोरसाने पुसो पुसो न च भले भूरे सुजनसाधु हीना पुषो वरे न गुरुसायि मामज रुसो रुसो रुषो विबुध चतुरतत्त्वविद् विबुधप्राज्ञानीरुषो रुसो, रुसो हि विदुषी श्रिया कुशल पण्डिता महीपते यति भज हे रुषो न गुरु सा वरे कधी ऋषो रुसो कवि ऋषे मुनि अनघषे धयोगे रुसो रुसो, रुसो।, रुसो हि गृह देवता निकुल ग्राम दे रुसो खल पिशाच हि मलिन डाकिने हे रुसो न दत्त गुरु साई मामजवरि कधी रुसो रुसो मृग कग कृमि अखिल जेव जन्तो रुसो रुसो विटप प्रस्तरा अचल we भावमागे खसो प्रपञ्चि मन यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं हनाकं महिमान् सजन्त यत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय प्रसय साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ स्वस्ते साम्राज्यं भोज्यं स्वराज्यं वैराज्यम् पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या धीशात् सार्वभौमः सार्वायुशान्तादा परार्धात् पृथिव्यै समुद्रपर्यन्ताया हे कराळिति तदप्येष श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य काम विश्वे देवा सभा नारायण वासुदेवाय सचिदानंद सद्गु साईनाथ महाराज परचरण वा कायज कर्मजवा श्रवणनयनजों मनसं वा विहतम वितवत्मस्व जय जय करुणाब्धे श्री प्रभो साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय